अथ श्री लक्ष्मी द्वादशनाम स्तोत्रम्। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं लोकसुन्दरी, पंचमं विष्णुपत्नी च, षष्ठं स्यात् वैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं सारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं तु लक्ष्मीः स्यात्, द्वादशं श्रीहरिप्रिया, द्वादशैतानि नामानि। त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं, तस्य पुण्यफलप्रदम्। द्विमासं सर्वकार्याणि, षण्मासाद्राज्यमेव च, संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं, दासीभूतसमस्तदेववनितां, लोकैकदीपाङ्कुरां, श्रीमन्मन्दकटाक्षलब्धविभव, ब्रह्मेन्द्रगङ्गाधरां, त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां, वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं लोकसुन्दरी, पंचमं विष्णुपत्नी च, षष्ठं स्यात् वैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं सारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं तु लक्ष्मीः स्यात्, द्वादशं श्रीहरिप्रिया, द्वादशैतानि नामानि। त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं, तस्य पुण्यफलप्रदम्। द्विमासं सर्वकार्याणि, षण्मासाद्राज्यमेव च, संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं, दासीभूतसमस्तदेववनितां, लोकैकदीपाङ्कुरां, श्रीमन्मन्दकटाक्षलब्धविभव, ब्रह्मेन्द्रगङ्गाधरां, त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां, वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं लोकसुन्दरी, पंचमं विष्णुपत्नी च, षष्ठं स्यात् वैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं सारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं तु लक्ष्मीः स्यात्, द्वादशं श्रीहरिप्रिया, द्वादशैतानि नामानि। त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं, तस्य पुण्यफलप्रदम्।
द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम्। द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम्। द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च
षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं
दासीभूत समस्त देववनितां लोकैकदीपांकुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदं। द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपांकुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदं। द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपांकुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात्
द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् 2 मासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पंचमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् 2 मासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पंचमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् 2 मासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां
वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् द्विमासं सर्वकार्याणि
षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदं द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदं द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च
षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् द्विमासं सर्वकार्याणि षण्मासाद्राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव च लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं
दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्।